ललाटं वीरभद्रो व्याच्चक्षुषे चोर्ध्वकेशभृत् भ्रूमध्यं भूतनाथो व्यान्नासिकां वीरविग्रहः कपाले कर्णयुगलं कन्धरं नीलकन्धरः वदनं भद्रकालीशो चुबुकं चन्द्रखण्डभृत् करौ पाशकरः पातु बाहू पातु महेश्वरः ऊरुस्थलं चोग्रदंष्ट्र आनन्दात्मा हृदम्बुजम् रुद्रमूर्तिर्नाभिमध्यं कटिं मे पातु शूलभृत् मूर्धानं पञ्चमूर्धाव्यान्निटलं निर्मलेन्दुभृत् कपोलयुग्मं कापाली जिह्वां मे जीवनायकः स्वसद्वयं पशुपतिर्लिङ्गं मे लिङ्गरूपधृत् सर्वाङ्गुलीः सर्वनाथो नखान्मे नागभूषणः पार्श्वयुग्मं शक्तिहस्तो सर्वाङ्गं देववल्लभः